नमस्कार मित्राणि शुभसन्ध्या। शिक्षाशास्त्री प्रवेशपरीक्षायां ये केऽपि सिद्धतां कुर्वन्ति तेषां कृते एव सत्रमिदमस्ति। सत्रे वयं चर्चां कुर्मः शिक्षण अभिरुचिसम्पर्के। अत्यन्तं महत्त्वपूर्णः भागः अस्ति एव। बहुविकल्पिताः प्रश्नाः अपि सन्ति, येषां सम्पर्के वयं सम्प्रति चर्चां कुर्मः। सत्रे स्वयं भवन्तः भागग्रहणं कुर्वन्तु, प्रश्नानाम् उत्तराणि अपि कामेण्ट् बाक्स् मध्ये अपि लिखन्तु, अन्तेपि सूचयन्तु भवन्तः कियत् अङ्कान् आनीतवन्तः। एतस्मात् सन्दर्भात् मुख्यतः ४४ अङ्काः अनिवार्यरूपेण इतः आगच्छति, अतः सत्रमिदम् अत्यन्तं महत्त्वपूर्णम् अस्ति। अतः भवन्तः अपि पश्यन्तु, अन्ये साकमपि एतत् लिङ्क् अपि शेर् कुर्वन्तु। एतस्य PDF भवन्तः टेलिग्राम्तः अपि प्राप्स्यन्ते एव। प्रारम्भं कुर्मः एव, पश्यामः के प्रश्नाः सन्ति। शिक्षण अभिरुचि इति शब्दस्य प्रारम्भिकसमये अर्थं जानन्तु। शिक्षणे अभिरुचि इत्युक्ते रुचिप्रदानार्थं भवन्तः किं करिष्यन्ति अथवा किं करणीयम्, एतस्मिन् सन्दर्भे एव प्रश्नः एतस्मात् सन्दर्भात् आगच्छति एव। प्रारम्भं कुर्मः सम्प्रति। प्रथमः प्रश्नः अस्ति, शिक्षकस्य भाषणशैली प्रश्नकरणशैली च कीदृशी स्यात्। यः शिक्षकः भवति तस्य भाषणशैली, तस्य प्रश्नकरणस्य शैली कीदृशी भवेत्। यान्त्रिकी, विचित्रा, विविधपूर्णा अथवा वैविध्यपूर्ण अथवा वैयक्तिकी। समीचीनम् उत्तरं ये जानन्ति ते कामेण्ट् बाक्स् मध्ये लिखन्तु एव। शिक्षकस्य भाषणशैली कीदृशी भवेत् अथवा प्रश्नकरणशैली कीदृशी भवेत्। यान्त्रिकी तु न भवति, यतोहि यान्त्रिकी इत्युक्ते तत्र क्षिप्रगत्या एव वक्तव्यं भवति, अतः एषः विकल्पः न भवति एव, अशुद्धं भवति। तदुपरान्तः अस्ति विचित्र। विचित्रशैल्या यदि शिक्षकः वदति चेत् तत्रापि छात्राणाम् उत्साहः न आगच्छति, अतः अयं विकल्पः अपि न भवति एव। परवर्ती समये अस्ति तृतीय विकल्प वैविध्यपूर्ण इत्युक्ते विविध डिफ्रेण्ट् इत्युक्ते विविधपूर्णा भवति, किञ्चित् अत्र भिन्नता कुत्र कुत्र शैली मध्ये भवति, अथवा वैयक्तिक अथवा छात्राणां दृष्टि आकर्षणं करणीयम्। अतः प्रथमविकल्पद्वयं कदापि न भवितुम् अर्हति, अतः द्वितीय अथवा तृतीय विकल्प भवितुम् अर्हन्ति। सम्यक् उत्तरं यदि पश्यामः चेत् तत्र समुचितविकल्पः भवति द्वितीय विकल्प वैविध्यपूर्णा इति, इत्युक्ते विविधपूर्णा भवेत् एव। तत्र कदाचित् भाषणशैली उच्चैः भवेत्, किञ्चित् कदाचित् निच्चैः भवेत्, कदाचित् आनन्दार्थं भवेत्, कदाचित् कठोरो भवेत्। अतः शिक्षकस्य भाषणशैली अथवा प्रश्नकरणशैली विविधपूर्णा भवेत् एव, वैविध्यपूर्णा भवेत्। वैयक्तिकदृष्ट्या केवलं ध्यानं भवति अत्र केवलं दुर्बलछात्राणां कृते एव। परवर्ती प्रश्नं पश्यन्तु। शिक्षणे भिन्नविधीनां प्रयोगः किमर्थं क्रियते। वयं तु शिक्षणं जानीमः एव, शिक्षादानक्षेत्रे किमर्थं भिन्नभिन्नपद्धतीनां भिन्नभिन्नविधीनां प्रयोगं भवति। एतैः शिक्षणं दीर्घं भवति, शिक्षणं शीघ्रं भवति, एतैः शिक्षकस्य कालयापनं भवति। एतत् प्रश्नम् एकवारम् अवगच्छन्तु एव। भिन्नभिन्नविधि, विधि इत्युक्ते जानन्ति वा। कदाचित् शिक्षकः किं करोति, कक्षां प्रति आगमनसमये उपकरणानि स्वीकृत्य आगच्छति, कदाचित् श्लोकपाठनसमये श्लोकावृत्ति कर्तुं वदति। एतद् विधि एका विधि भवति एव। अतः किमर्थं सः एका नूतनविधीनां प्रयोगं कक्ष्यशिक्षणे करोति, एतत् प्रश्नं करोति एव। 4 विकल्पाः सन्ति, यदि पश्यामः चेत् तत्र समुचितविकल्पः भवति। एते शिक्षणं प्रभावपूर्ण भवति। यदि कक्षाशिक्षणे वयं विधीनां प्रयोगं कुर्मः तर्हि कक्षाशिक्षणं किं भवति, प्रभावयुक्तं भवति। यथा गद्यमस्ति, गद्यशिक्षणे शिक्षकः तत्र श्लोकाः न भवन्ति, अतः तत्र आवृत्तिनिमित्तं न सूचयति, केवलं सारांशं तत्र बोधयति। किन्तु पद्यशिक्षणे अथवा श्लोकशिक्षणे शिक्षकः अत्र किं करोति, श्लोकं भवतु अथवा पद्यं भवतु, श्लोकपद्य इत्यादि क्षेत्रे शिक्षकः किं करोति, श्लोकानां पद्यानाम् आवृत्तिनिमित्तं वारं वारं वदति। एतद् रटनार्थं सूचयति। किमर्थं, व्याकरणशिक्षणे सूत्राणां किं करोति, सूत्राणाम् अभ्यासाय एव च सूचयति। कारणं किं भवति, सूत्राणां रटनाय सूचयति। तत्र अर्थं भवति, लक्ष्यं भवति, भिन्नभिन्नविधिः भवति, तेन छात्रस्य पठने रुचिः आगमिष्यति। अतः सः भिन्नभिन्नविधीनाम् एव व्यवहारं करोति कक्षाशिक्षणे। समुचितविकल्पः अत्र प्रथमविकल्पः एव। परवर्ती प्रश्नः अस्ति, शिक्षणार्थं योजना कदा निर्मेया। यदि पाठनाय योजना कदा निर्माणं करणीया। पाठनात् परं, यदा कदापि, पाठनात् पूर्वं, पाठनकाले। योजना भवन्तः कदा निर्माणं कुर्वन्ति इत्युक्ते कापि योजना अस्ति, यथा कुत्रचित् भवन्तः गच्छन्ति, इदानीं भवन्तः देहलीं गन्तुम् इच्छन्ति, अथवा भवन्तः शिक्षाशास्त्री प्राप्तवन्तः, इदानीं भवन्तः देहलीं प्रति गन्तव्यम् अस्ति, मुख्यालयम् अथवा तिरुपतिम् अथवा जगन्नाथविश्वविद्यालयं। तदर्थं भवन्तः कदा योजनां कुर्वन्ति इत्युक्ते गमनात् पूर्वम्। अतः तथैव शिक्षकः शिक्षणक्षेत्रे कदा योजनां निर्माणं करोति, पाठनात् पूर्वं। शिक्षकः पाठयति, पाठनात् पूर्वमेव
स योजनां करोति अद्य मम एतावत् विषयः पाठनीयः अथवा एकस्य अंशस्य पाठनीयः 14 अथवा 4 प्रश्नाः पृष्टव्या पुनश्च गृहकार्ये तावत् दातव्या गृहकार्यम् एतावत् दातव्यम् एवं प्रकारेण स योजना निर्माणं करोति इत्युक्ते शिक्षणार्थं योजना कदा निर्माणं भवति इत्युक्ते पाठनात् पूर्वं योजना निर्माणं भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। यदा कक्षायां कोऽपि छात्रः उत्तरं वक्तुं समर्थो न भवति तदा अध्यापकः किं कुर्यात्? पश्यामः वयं यदा कदा किं भवति कक्षायां केचन छात्राः वयं यदि प्राक्टिकल् कक्षां प्रति गच्छन्ति अथवा कुत्रचित् गृहशिक्षाम् इत्युक्ते कोचिङ्ग् अथवा ट्यूशन् मध्ये पाठयन्ति तत्र भवन्तः पश्यन्ति एव कक्षायां केचन छात्राः उत्तरं वक्तुं समर्थाः न भवन्ति। तस्मिन् समये भवन्तः किं कुर्वन्ति कदाचित् तं ताडयन्ति अथवा भर्त्सनां कृत्वा उपवेशयन्ति। किन्तु प्रकृतपक्षे किं करणीयं? यदि कक्षायाम् एकः छात्रः उत्तरं न वदति तर्हि शिक्षकस्य किं दायित्वं? स्वयम् उत्तरम् अस्माकं स्वयं वक्तव्यं, शारीरिकदण्डः दद्यात्, शारीरिकदण्डः दातव्यम्, अन्यान् छात्रान् उत्तरं वक्तुम् आदिशेत्। यदि सः न वदति चेत् अन्यछात्रं वक्तुं वयं वदामः। छात्राणाम् अनुत्तरस्य कारणं ज्ञातव्यम् अथवा छात्राणाम् उत्तर न कथनस्य कारणं ज्ञातव्यं। पश्यामः चेत् अत्र समुचितविकल्पः भवति एव अन्तिमविकल्पः एव छात्राणाम् अनुत्तरकारणं ज्ञातुं यतेत। इत्युक्ते छात्रः किमर्थम् उत्तरं न उक्तवान्, तस्य कुत्र समस्या अस्ति, तस्य अवबोधने समस्या अस्ति वा तस्य कथने समस्या अस्ति एतत् अस्माकं ज्ञातव्यमेव। अतः मुख्यं भवति अत्र नाम समुचितम् उत्तरं भवति छात्राणाम् अनुत्तरकारणं ज्ञातुं यतेत। अन्यथा बहुजनाः एवं कुर्वन्ति स्वयम् उत्तरेत् इति विकल्पं चयनं कुर्वन्ति। दण्डं तु न दातव्यम् अतः एवं विकल्पः न भवति किन्तु प्रथमं विकल्पं बहुजनाः स्थापयन्ति किन्तु तद् असमीचीनं भवति। सम्यक् विकल्पः भवति छात्राणाम् अनुत्तरकारणं ज्ञातव्यं, किमर्थं सः उत्तरं न वदति एतद् ज्ञातव्यं, तदनुगुणम् अस्माकं व्यवस्था करणीया एव। परवर्ती प्रश्नं प्रति गच्छामः। पञ्चमः प्रश्नः। कक्षाप्रबन्धनस्य मुख्यम् उत्तरदायित्वं कस्य? कक्षाशिक्षादानक्षेत्रे कक्षा प्रबन्धनम् इत्युक्ते व्यवस्था करणीया। कक्षा व्यवस्थितरूपेण स्थापनार्थं मुख्यदायित्वं कस्य भवति? कक्षानायकस्य, कक्षाशिक्षकस्य, संस्कृताध्यापकस्य, गणिताध्यापकस्य। कक्षां प्रबन्धने इत्युक्ते व्यवस्थितरूपेण कक्षां यदि व्यवस्थितरूपेण भविष्यति तत्र मुख्यम् उत्तरदायित्वं भवति कक्षाशिक्षकस्य। यः कक्षाशिक्षकः अस्ति यदि सः सम्यक् रूपेण कक्षां सञ्चालयति तर्हि कक्षाशिक्षणं समुचितरीत्या भवति एव। अतः कक्षाप्रबन्धने मुख्यं दायित्वं भवति उत्तरदायित्वं भवति कक्षाशिक्षकस्य। कदाचित् सः शिक्षकः संस्कृतशिक्षकः भवितुम् अर्हति, गणितशिक्षकः भवितुम् अर्हति, किन्तु तत्र मुख्यः भवति सः कीदृशः भवति? कक्षाशिक्षकः इति। कक्षाशिक्षकः एव कक्षानायकस्य योजनां करोति, अनन्तरं कक्षा व्यवस्थितरूपेण चलति। अतः कक्षाप्रबन्धनस्य मुख्यम् उत्तरदायित्वं भवति कक्षाशिक्षकस्य उपरि एव, इत्युक्ते क्लास् टीचर् भवति। कक्षा व्यवस्थितरूपेण कदा भवति? क्लास् टीचर् द्वारा भवति एव। परवर्ती प्रश्नः अस्ति। शिक्षकेन शिक्षणस्य कः पक्षः अवलम्बनीयः? कलात्मकः, वैज्ञानिकपक्षः, उभौ अपि न किमपि? शिक्षकेन अर्थात् शिक्षकद्वारा शिक्षणस्य नाम पाठनस्य कः पक्षः अवलम्बनीयः? शिक्षकद्वारा कः पक्षः अवलम्बनीयः उत्तमशिक्षादानार्थं? कलात्मक इत्युक्ते विभिन्नकलानां प्रयोगः करणीयः। वैज्ञानिकपक्षः इत्युक्ते वैज्ञानिकदृष्ट्या यत् किमपि पक्षः सम्यक् तद् उभौ अपि अथवा प्रथम द्वितीय विकल्प अथवा न किमपि। सम्यक् विकल्पं पश्यामः चेत् अत्र समुचितविकल्पः भवति उभौ अपि, इत्युक्ते कलात्मकपक्षस्य अवलम्बनीयः, वैज्ञानिकपक्षस्य अपि अवलम्बनीयः एव। परवर्ती प्रश्नं प्रति गच्छामः। सप्तमः प्रश्नः। शिक्षकस्य महत्त्वपूर्णं कार्यम् अस्ति छात्राणां मूल्याङ्कनम्, अध्ययनयोग्यपरिस्थितीनां निर्माणं, छात्राणां दोषज्ञापनम्, अतिरिक्तकालांशे अपि पाठनं। चत्वारि विकल्पाः सन्ति। शिक्षकस्य सर्वाधिकं महत्त्वपूर्णं कार्यं किम् अस्ति? छात्राणां मूल्याङ्कनं। केवलं छात्राणां मूल्याङ्कनं करिष्यति वा? सः कियत् सम्यक् पठति न पठति एतत् केवलं मूल्याङ्कनकरणेन किं छात्राः स्वयं नाम अध्यापनं कर्तुं शक्नुवन्ति वा? मूल्याङ्कनं तु आवश्यकम् अस्ति एव, किन्तु मूल्याङ्कनार्थं शिक्षणं त्यजामः वा? अध्ययनयोग्यपरिस्थितीनां निर्माणम्। अत्र द्वितीयविकल्पः भवति छात्राः यथा कथम् अपि अध्ययनं करिष्यन्ति तदर्थम् उपयुक्तपरिस्थितीनां निर्माणम्। अयं विकल्पः कदाचित् भवितुम् अर्हति एव। छात्राणां दोषज्ञापनं, केवलं छात्राणां कुत्र कुत्र दोषः भवति तद् वदामः, एतत् मूल्याङ्कने एव आगच्छति, अतः अयं तृतीयविकल्पः कदाचित् न भवति एव, यदि द्वितीयविकल्पः आगच्छति एव। अतिरिक्तकालांशः अपि पाठनीयम्। अतिरिक्तकालांशः यदि एक्स्ट्रा क्लास् प्राप्नोति तत्रापि पाठनम्, अयं विकल्पः भवति एव।
इति पश्यामः चेत् अत्र समुचितविकल्पः भवति द्वितीयविकल्पः अध्ययनयोग्यपरिस्थितीनां निर्माणं। तत्र शिक्षकस्य मुख्यं दायित्वं भवेत् अथवा शिक्षकस्य सर्वाधिकमहत्त्वपूर्णं कार्यम् अस्ति यद् अध्ययनयोग्यपरिस्थितीनां निर्माणं। यथा छात्राः सम्यक् रूपेण पठिष्यन्ति तथैव परिस्थितीनां निर्माणं करणीयमेव। परवर्ती प्रश्नं पश्यामः। अध्यापकस्य कार्यक्षमता वर्धते। अध्यापकस्य कार्यक्षमता कदा वर्धनं भवति? पदोन्नतिप्रदानेन, कठोरप्रशासनेन, कृतकार्यस्य प्रोत्साहनेन, उत्तमवेतनेन। अध्यापकस्य कार्यदक्षता कदा वर्धनं भवति? वर्धते इत्युक्ते वर्धनं भवति पदोन्नतिप्रदानेन। यदि पदोन्नतिप्रदानं कुर्मः, तेषां कृते केवलं पदोन्नतिप्रदानं कुर्मः तेन भवति वा? न। यदि कश्चन शिक्षकः उत्तमरूपेण न पाठयति तस्य पदोन्नतिः कुर्मः, सः हैस्कूल् मध्ये टीचर् आसीत् अनन्तरं भवतः तमेव प्राचार्यं करोति इत्युक्ते प्रधानाचार्यं भवति वा? कठोरप्रशासनेन, स्ट्रिक्ट् नियमः यदि भवति, कठोरप्रशासनं यदि तत्र भवति तेन भवति वा? न। कृतकार्यस्य प्रोत्साहनेन। कथं भविष्यति इत्युक्ते सः यत् किमपि कार्यं करोति तस्य प्रोत्साहनं यदि वयं प्रदानं कुर्मः, सम्यक् कार्यं करोति एवं प्रकारेण यदि प्रोत्साहनं वयं दद्मः तेन एव तस्य अध्यापकस्य कार्यक्षमतायाः वृद्धिः भवति एव। उत्तमवेतनप्रदानेन अपि शिक्षकाणां कार्यक्षमतायाः वृद्धिः न भवति। अतः सम्यक् विकल्पः अत्र तृतीयविकल्पः एव। परवर्ती प्रश्नः अस्ति। कक्षायां शिक्षणं प्रभावितं न भवति। कक्षाशिक्षणं कदा प्रभावितं न भवति? वातावरणेन, अध्यापकेन, छात्रेण, क्रीडाङ्गणस्य आकारेण। यदि सम्यक् विकल्पम् अत्र पश्यामः, समुचितविकल्पः भवति वातावरणेन। यदि सम्यक् वातावरणं नास्ति, वातावरणद्वारा एव शिक्षणं प्रभावितं भवति एव। यदि विद्यालयस्य समीपे रेलस्थानकम् अस्ति तर्हि मध्ये मध्ये रेलयानं गच्छति, कू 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 शब्दं भवति, शिक्षणे छात्राणां रुचिः न आगच्छति। तथैव नाम विविधाः विकल्पाः सन्ति, विविधाः नाम समस्या, बह्व्यः समस्याः सन्ति एव। कक्षायां शिक्षणं यदि प्रभावितं कर्तुम् इच्छामः तदर्थं वातावरणस्य, उत्तमवातावरणस्य एव निर्माणं करणीयमेव। परवर्ती प्रश्नं प्रति गच्छामः। दशमप्रश्नः अस्ति एव। शिक्षणं नाम किं? शिक्षणम् इत्युक्ते किं भवति? भाषणं, लेखनं, वाचनं, बोधनं। समुचितविकल्पं पश्यामः चेत् तत्र समुचितविकल्पं भवति शिक्षणं नाम बोधनं। पाठनीयं नाम केवलं भाषणं दातव्यम् इति न, लेखनम् अपि करणीयम् इति न, वाचनम् अपि न। वाचनं भाषणं समानं भवति एव। अतः सम्यक् उत्तरं भवति बोधनं। शिक्षणं नाम बोधनं। वयं यत् किमपि पाठयामः तस्य बोधनं भवतु, तदेव अस्माकं लक्ष्यं भवेत् एव। परवर्ती प्रश्नः अस्ति। वैदिककाले शिक्षा कीदृशी आसीत्? लैखिकी, साङ्केतिकी, मौखिकी, प्रायोगिकी। इत्युक्ते वैदिकयुगे शिक्षा व्यवस्था कीदृशी आसीत्? लेखिका इत्युक्ते लेखनयुक्तम् आसीत्। साङ्केतिकी केवलं सङ्केतरूपेण एव, कुत्रचित् किमपि कर्तव्यम् अथवा वक्तव्यं च सङ्केतरूपेण आसीत्। अथवा मौखिकी, केवलं मौखिकरूपेण। अयं विकल्पः कदाचित् भवितुम् अर्हन्ति। प्रायोगिकी अथवा प्राक्टिकल् आसीत्। पश्यामः चेत् अत्र समुचितविकल्पः भवति प्रायोगिकी इति। वैदिककालस्य या शिक्षाव्यवस्था आसीत् तत् प्रायोगिकी आसीत्। इत्युक्ते छात्राः तु तत्र मौखिकरूपेण पठन्तः आसन्, कदाचित् लिखितरूपेण पठन्तः आसन्, कदाचित् रटनं कृत्वा स्मरणशक्तिमध्ये स्थापयन्तः आसन्। तथापि तत्र ते किं कृतवन्तः नाम प्रयोगं कृतवन्तः। गुरुकुलेषु छात्रः उद्यानस्य कथं निर्माणं करणीयं, प्रायोगिकरूपेण एव सर्वम् अध्ययनं कृतवन्तः एव। परवर्ती प्रश्नः अस्ति। बौद्धशिक्षायाः प्रमुखं केन्द्रम् आसीत् तक्षशिला, पाटलिपुत्रं, विक्रमशिला, पुरातनविश्वविद्यालयाः सन्ति एव भारतस्य। बौद्धशिक्षायाः प्रमुखं केन्द्रम् एतेषु कुत्र आसीत् एव? तक्षशिला, पाटलिपुत्रं, विक्रमशिला, नालन्दा। भारतवर्षे बौद्धिकशिक्षायाः अर्थात् बौद्धशिक्षायाः अधिकं प्रचारं भवति अशोकात् परम्। अशोकः यदा यदा यत्र यत्र गतवान्, यत्र यत्र नाम शासनं कर्तुं गतवान्, तत्र तत्र बौद्ध नाम शिक्षया वर्धनम् अभवत् एव। अतः समुचितविकल्पः नालन्दः इति भवति। पुरातनशिक्षणकेन्द्रं भवति, तत्र बौद्धशिक्षया अधिकं प्रचारप्रसारम् आसीत् एव। परवर्ती प्रश्नं पश्यामः। एतेषु कः संस्कारः शिक्षाप्रवेशस्य अर्थं बोधयति? एतेषु कः संस्कारः शिक्षाप्रवेशस्य अर्थं बोधयति? गर्भधानं, चूडाकर्मः, उपनयनं, पाणिग्रहणं। किञ्चित् सामान्यरूपेण अवगच्छन्तु एव। गर्भधानम् इत्युक्ते गर्भे यदा शिशुः भवति तदा एव यत् कार्यं चलेत् तदेव उच्यते गर्भधानम् इति। अनन्तरम् अस्ति चूडाकर्मः, तद् जन्मात् परं भवति एव। उपनयनम्, उपनयनकर्मात् परमेव छात्रः किं करोति? शिक्षकस्य गृहम् अथवा गुरुकुलं प्रति गच्छति।
उपनयन कर्म गुरु एव करोति, अतः समुचित विकल्प अत्र भवति उपनयनं। पाणिग्रहणम् इत्युक्ते विवाहकार्यं तु न भवति, विवाहकार्यात् परं शिक्षाक्षेत्रे प्रवेशं न भवति, अतः समुचित विकल्प अत्र भवति द्वितीय विकल्प बी विकल्पः उपनयनम् इति। उपनयनक्षेत्रे एव शिक्षाक्षेत्रे प्रवेशः भवति एव। परवर्ती प्रश्नः अस्ति, यदि भवतः कक्षायाम् एकः छात्रः गृहकार्यं न करोति तदा भवान् किं करिष्यति? कक्षातः बहिर्गच्छतु इति आदिक्ष्यति, प्रधानाचार्यं सूचयिष्यति, तस्य कारणं ज्ञास्यति, कारणं ज्ञात्वा निवारणाय सहायतां करिष्यति। प्रश्नः अस्ति एवं, यदि भवतः कक्षायां कश्चन छात्रः गृहकार्यं न करोति तत्र भवान् किं करिष्यति? चत्वारः विकल्पाः सन्ति, यदि पश्यामः चेत् तत्र समुचितविकल्पं भवति कारणं ज्ञात्वा तस्य सहायतां करिष्यति। एतद् भवति निदानात्मकशिक्षा, उपचारात्मकशिक्षा। यदा कदापि छात्रः अथवा छात्रः परीक्षायां सम्यक् कार्यं न करोति, गृहकार्यं न करोति, कक्षायां दुष्टं भवति इत्युक्ते शिक्षकस्य वार्तां न शृणोति, तस्मिन् क्षेत्रे सर्वदा तस्य कारणं ज्ञातव्यं, तस्य निवारणम् अपि करणीयमेव, स्वयमेव करणीयं। कक्षातः बहिः गच्छतु एवं न वक्तव्यं, प्रधानाचार्यं सूचयतु अपि न, तस्य कारणं ज्ञातव्यं प्रारम्भिकसमये। अनन्तरं प्रधानशिक्षकस्य प्रधानाचार्यस्य समीपे प्रेषयिष्यति, किन्तु प्रारम्भिकसमये तस्य कारणं ज्ञातव्यम्, अनन्तरं तस्य निवारणाय सहायता करणीयं। तदनन्तरं यदि न भवति चेत् प्रधानाचार्यं सूचनीयम्, अन्ते कक्षातः बहिर्गन्तव्यं नाम प्रेषणीयमेव। परवर्ती प्रश्नं पश्यन्तु, शिक्षकः छात्रेभ्यः गृहकार्यं ददाति यतोहि शिक्षणे तद् अनिवार्यसोपानमस्ति, छात्राणां स्वाध्याये रुचिः वर्धते, छात्राः गृहकार्यं कर्तुं वाञ्छन्ति, संरक्षकः सन्तुष्टाः भवन्ति। एवं प्रकारेण प्रश्नाः सन्ति, एकवारं बोधयामि एव। वयं गृहकार्यं किमर्थं दद्मः? शिक्षणे तद् अनिवार्यं सोपानमस्ति, एतत् शिक्षणे अनिवार्यम् एकं पाठ अस्ति, तदर्थं दद्मः वा? न, एतत् पाठ वर्तते एव, शिक्षणे एकं सोपानं भवति एव, किन्तु तदर्थं गृहकार्यं दातव्यम् इति नियमः नास्ति। शिक्षणस्य एकं सोपानम् अस्ति, किन्तु दातव्यम् इति सर्वदा नियमः नास्ति। छात्राणां स्वाध्याये रुचिः वर्धते, छात्राः किं कुर्वन्ति? गृहकार्यं सम्प्राप्य गृहं गत्वा पठनीयम्, एतद् मम पठनीयम् अस्ति, अद्य एतद् विद्यालये दत्तवन्तः, तदर्थं गृहं गत्वा स्वाध्याये, अर्थात् स्वयम् अध्यापनं करोति एव, स्वयं पठनं करोति, स्वाध्याये छात्राणां रुचिः वर्धते। छात्राः गृहकार्यं कर्तुं वाञ्छन्ति, छात्राः गृहकार्यं कर्तुम् अत्यधिकम् इच्छन्ति, न, अयं विकल्पः तु कदापि न भवति। भवन्तः अपि कदाचित् गृहकार्यं कर्तुं न इच्छन्ति, अहमपि न इच्छामि। संरक्षकः सन्तुष्टः भवन्ति, ये शिक्षकाः सन्ति अथवा ये परिवारजनाः सन्ति ते नाम बहु सन्तुष्टः भवन्ति, अद्य विद्यालये बहु गृहकार्यं छात्रः प्राप्तवान् अथवा मम पुत्रपुत्री प्राप्तवान्, अद्य सः गृहं समागत्य स्वस्य कार्ये व्यस्ततां भविष्यति, एतत् ते तु इच्छन्ति, किन्तु मनोविज्ञानदृष्ट्या अयं विकल्पः अपि सम्यक् न भवति। अतः सम्यक् विकल्पः अत्र अस्ति, द्वितीयविकल्पः, छात्राणां स्वाध्याये रुचिः वर्धते एव, गृहकार्यं सम्प्राप्य गृहं गत्वा शिक्षणकार्ये एव सः संलग्नः भवति एव, अतः सम्यक् विकल्पः द्वितीयविकल्पः एव। परवर्ती प्रश्नः अस्ति, गृहकार्यदानस्य उद्देश्यम् अस्ति अधीतस्य दृढीकरणं, भाषणकौशलस्य विकासः, वाचनकौशलस्य विकासः, श्रवणकौशलस्य विकासः। गृहकार्यप्रदानस्य किम् उद्देश्यम् अस्ति? पश्यामः चेत् अत्र समुचितविकल्पम् अस्ति अधीतस्य दृढीकरणं, यत्किमपि छात्रः नाम अधीतवान् तस्य दृढीकरणम् एव तत्र गृहकार्यस्य प्रमुखम् उद्देश्यं भवति एव। यत्किमपि वयं विद्यालये पाठितवन्तः तत् आधृत्य एव वयं गृहकार्यं दद्मः एव, न तु बहिस्तः। वयं विद्यालये काककथां पाठयामः, पञ्चतन्त्रतः किमपि गृहकार्यं न दद्मः एव, यत्किमपि पाठयामः तदेव भवन्तः किञ्चित् लिखित्वा आगच्छतु, अतः स्मृत्वा आगच्छतु, तदर्थमेव दद्मः एव, अतः सम्यक् विकल्पः भवति अधीतस्य दृढीकरणमेव। परवर्ती प्रश्नः अस्ति, शिक्षा एतदर्थम् अपेक्ष्यते, जनं विद्वांसं कर्तुं, जनं स्वावलम्बिनं कर्तुं, जनः धनार्जनं योग्यं कर्तुं, जनं विवाहार्थं सिद्धं कर्तुं। शिक्षा किमर्थम् आवश्यकं भवति? पश्यामः चेत् विद्वांसं कर्तुं विद्वान् कर्तुम् आवश्यकम् अस्ति वा? कदाचित् भवति, किन्तु अन्यान् विकल्पान् अपि द्रष्टव्यं किञ्चित्। जनं स्वावलम्बिन् कर्तुम् इत्युक्ते स्वदक्षतया सह दक्ष भवतु, स्वज्ञानेन सह दक्ष भवतु, स्वावलम्बी भवतु, तदर्थम् आवश्यकं वा? अयं विकल्पः इतोपि सम्यक् भवति अत्र। परवर्ती, जनः धनार्जनयोग्यं कर्तुं, यः जनः अस्ति सः धनार्जने दक्ष भवतु, तदर्थं वा? न। विवाहार्थं सिद्धं कर्तुं न, अतः समुचितविकल्पः अत्र भवति द्वितीयविकल्पः, जनं स्वावलम्बी कर्तुम् एव शिक्षा अत्यन्तम् आवश्यकं भवति एव। परवर्ती प्रश्नः अस्ति, ग्रामीणक्षेत्रे शिक्षायाः विकासस्य प्रधानलक्ष्यं किम्? ग्रामीणक्षेत्रे शिक्षायाः मुख्यं लक्ष्यं किं भवति?
प्राथमिकप्रौढशिक्षायोः प्रचारः, नगरसुखस्य बोधनम्, उच्चशिक्षणस्य ज्ञानप्रदानं, ग्रामात् बहिर्गमनस्य मार्गदर्शनं। पश्यामः चेत् अत्र समुचितविकल्पः भवति एव। प्रथमविकल्पः ग्रामीणक्षेत्रे शिक्षायाः प्रमुख उद्देश्यमस्ति प्राथमिक पुनश्च प्रौढ एतत् शिक्षायोः प्रचारः एव अस्माकं ग्रामीणक्षेत्रे एव मुख्यं लक्ष्यं भवति। नगरस्य सुखप्राप्तिः न, उच्चशिक्षणस्य ज्ञानप्रदानं नाम विद्या ग्रामीणक्षेत्रे पठति चेत् स उच्चविद्यालयं गमिष्यति, कदाचित् तस्य आवश्यकता न भवति एव। ग्रामात् बहिर्गमनमपि न भवति। समुचितविकल्पः अत्र प्रथमविकल्पः भवति एव। परवर्ती प्रश्नः अस्ति अभिभावकः स्वबालकार्थं शिक्षकेन किम् अभिलषति। एक अभिभावकः स्वस्य छात्राणां कृते स्वबालकानां कृते शिक्षकेन किम् अभिलषति। सपक्षव्यवहारम्, अतिप्रेमप्रदर्शनम्, आत्म अभिव्यक्त्यार्थम् अवसरकल्पनम् अथवा वेशधारणक्षमताम्। पश्यामः चेत् अत्र समुचितविकल्पः भवति आत्म अभिव्यक्त्यार्थम् अवसरप्रकल्पनम्। एकः छात्रः नाम आत्म अभिव्यक्तेः अवसरप्रकल्पनम् एव शिक्षक नाम अभिभावकानां मुख्यं लक्ष्यं भवति। प्रत्येकः अभिभावकः एतदेव इच्छति नाम कथं सः छात्रः तस्य पुत्रः अथवा पुत्री आत्म अभिव्यक्तिः करिष्यति तदर्थमेव। अतः सम्यक् विकल्पः अत्र एतदेव भवति, तृतीयविकल्पः एव। परवर्ती प्रश्न अस्ति संस्कृत शिक्षा आयोगस्य समयः कः। 1947, 48, 50, 51, 54, 55, 56, 57। पश्यामः चेत् अत्र प्रत्येकस्मिन् 1950-51 मध्ये किमपि शिक्षाक्षेत्रे न अभवत्। 1947-48 मध्ये विश्वविद्यालय आयोगस्य निर्माणं भवति, यत् राधाकृष्णन् आयोगः अस्ति। 1944-45 मध्ये माध्यमिकशिक्षा आयोग अथवा मुदालियर आयोगस्य निर्माणं भवति। 1956-57 तमवर्षे एव संस्कृतशिक्षा आयोगस्य निर्माणं भवति, यस्य मुख्यः आसीत् अत्र सम्यक् विकल्पः अत्र भवति। 1956-57 तमवर्षे संस्कृतशिक्षा आयोगस्य एव निर्माणं भवति एव। अत्र मुख्यः आसीत् एव सुनीता चटर्जी। अनन्तरमेव संस्कृत आयोगविषये भिन्नं वीडियो निर्माणं कृतवान्, तदपि भवन्तः द्रष्टुम् अर्हन्ति एव। परवर्ती प्रश्नं प्रति गच्छामः। भारतीय शिक्षा आयोगस्य अध्यक्षः कः आसीत्। बहु उत्तमः प्रश्नः अस्ति एव। भारतीय शिक्षा आयोगस्य अध्यक्षः कः आसीत्। भारतीय शिक्षा आयोगस्य प्रमुखः डॉक्टर दौलत सिंह कोठारी अथवा लक्ष्मणस्वामी मुदालियर, डॉक्टर एस राधाकृष्णन्, डॉक्टर जाकिर हुसैन। चत्वारः एव नाम शिक्षाशास्त्रिणः सन्ति। अत्र सम्यक् विकल्पः भवति एव। भारतीय शिक्षा आयोगस्य मुख्यः आसीत् डॉक्टर दौलत सिंह कोठारी, इत्युक्ते केचन पीठं डॉक्टर अथवा DS कोठारी अपि वदन्ति। तस्य नाम्ना एव कोठारी आयोगस्य निर्माणं भवति। कोठारी आयोगस्य निर्माणं यदि पश्यामः चेत् 14 जुलै मासस्य 1964 तमवर्षे एव निर्माणम् अभवत् एव। कोठारी आयोगस्य निर्माणं कदा अभवत्। 14 जुलै 1964 तमवर्षे। एतस्य कोठारी आयोगस्य अपि प्रमुखः आसीत् डॉक्टर दौलत सिंह कोठारी महोदय, पुनश्च भारतीय शिक्षा आयोगस्य अपि एषः अध्यक्षः आसीत्। अनन्तरम् अस्ति डॉक्टर लक्ष्मणस्वामी मुदालियर। अयं महोदय आसीत् माध्यमिक शिक्षा आयोगस्य मुख्यः, यस्य निर्माणं अभवत् 1954-55 तमवर्षे। तस्य नाम्ना अपि अयं विकल्पः चलति, नाम अयं विभागः तदापि प्रसिद्धः आसीत् मुदालियर आयोगः इति। तस्य मुदालियर आयोगः अथवा माध्यमिकशिक्षा आयोगः कदा अभवत् 1954 तमवर्षे। अनन्तरम् अस्ति परवर्ती डॉक्टर एस राधाकृष्णन् महोदयस्य नाम्ना एव विश्वविद्यालय आयोगः, विश्वविद्यालय आयोगस्य निर्माणम् अभवत् 1948 तमवर्षे एव। विश्वविद्यालयक्षेत्रे शिक्षणस्य वर्धनार्थं 1948 तमवर्षे एव एतस्य निर्माणम् अभवत् एव। अतः एवं प्रकारेण त्रयाणां विकल्पानां विषये ज्ञातवन्तः। अत्र सम्यक् विकल्पः भवति भारतीय शिक्षा आयोगस्य अध्यक्षः डॉक्टर दौलत सिंह कोठारी महोदय, यस्य निर्माणम् अथवा कोठारी आयोगस्य निर्माणं 1964 तमवर्षे एव अभवत् एव। परवर्ती प्रश्नं प्रति गच्छामः। भारते बालानां विकासे महती समस्या अस्ति। भारते छात्राणां विकासक्षेत्रे एका महती समस्या का भवति। खाद्यपदार्थानां न्यूनता, शिक्षकाणाम् अनवधानता, कुपोषणं, स्थूलता। पश्यामः चेत् अत्र समुचितविकल्पः भवति शिक्षकाणाम् अनवधानता, इत्युक्ते शिक्षकाः सम्यक् रूपेण ध्यानं न प्रयच्छन्ति, यस्मात् कारणात् छात्राः किं भवन्ति, भारतीयबालाः किं भवन्ति, शिक्षणे तथा अभिरुचिं न प्रदर्शयन्ति। अतः समुचितविकल्पः द्वितीयविकल्पः भवति। भारते बालानां विकासे महती का समस्या, शिक्षकाणाम् अनवधानता इति भवति एव। परवर्ती प्रश्नः अस्ति यदि सर्वेषां बालानाम् एका एव समस्या स्यात् तर्हि तस्याः समस्याः समाधानं कथं करणीयम्। एकैकशः आदौ वयसा कनिष्ठानां, सामूहिकरूपेण आदौ वयसा ज्येष्ठानां।
पश्यामः चेत् अत्र समुचितविकल्पः भवति एव सामूहिकरूपेण यदि सर्वेषां छात्राणां समानसमस्या अस्ति, यदि सर्वे छात्राः समानरूपेण एव पीडिताः भवन्ति, यदि एकस्यां कक्षायां यदि सर्वे छात्राः यदि नाम समानरूपेण नाम पठितुं न शक्नुवन्ति, संस्कृतपुस्तकम् एकस्य षष्ठीकक्षायाः छात्राः किं कुर्वन्ति, संस्कृतपुस्तकं पठितुं न शक्नुवन्ति, तस्मिन् स्थाने भवन्तः किं करिष्यन्ति, नाम सर्वेषां छात्राणां समानसमस्या अस्ति, अतः भवन्तः सामूहिकरूपेण ध्यानं तत्र ददाति। यदि षष्ठीकक्षे यदि एकः छात्रः यदि पठितुं न अर्हति तर्हि एकैकस्य छात्रं भवान् द्रष्टुम् अर्हति, व्यक्तिगतध्यानं तत्र दातुम् अर्हति, किन्तु अत्र समुचितविकल्पः भवति एव सामूहिकरूपेण। यदि छात्राः कक्षायाः यदि सर्वे छात्राः समानसमस्याः यदि नाम सम्मुखीताः सन्ति तदर्थं सामूहिकरूपेण ध्यानं दातव्यमेव। परवर्ती प्रश्नः अस्ति सत्यं वद धर्मं चर स्वाध्यायात्मा प्रमत्तः इत्यादीनि वाक्यानि कीदृशानि मूल्यानि उत्पादयन्ति, जीवनमूल्यानि, राजसिकमूल्यानि, केवलं भारतीयमूल्यानि, तामसिकमूल्यानि। पश्यामः चेत् अत्र समुचितविकल्पः भवति एव जीवनमूल्यानि। सत्यं वद धर्मं चर स्वाध्यायान् न प्रमत्तः, एवं प्रकारेण नाम वाक्यानि अस्माकं जीवनमूल्यं प्रदर्शयति, जीवने किं करणीयं, जीवने सत्यं सर्वदा वक्तव्यं, धर्मम् आचरणीयं, स्वाध्याय इत्युक्ते स्वयम् अध्ययनं कर, स्वाध्यायात् न प्रमदितव्यम् इत्युक्ते न अन्यत्र गन्तव्यम्, एतादृशानि वाक्यानि जीवनमूल्यं प्रदर्शयति एव। तत् सम्यक् विकल्पः अत्र प्रथमविकल्पः भवति एव। परवर्ती प्रश्नः अस्ति अधिगमः नाम किम्, अधिगमः इत्युक्ते किं भवति, कक्षा स्वीकरणं, बालबोधनं, शिक्षणं किमपि न। पश्यामः चेत् अत्र समुचितविकल्पः भवति बालबोधनम् इति, छात्रान् बोधनम् एव अधिगमः भवति। यदि अधिगम इति शब्दस्य अर्थं भवन्तः अवगच्छन्तु, अधिगमः नाम जीवने स्थायी परिवर्तनम् एव अधिगमः भवति, इत्युक्ते भवन्तः धूम्रपानं कुर्वन्ति, इदानीं धूम्रपानं त्यक्तवन्तः, इदानीं भवतः जीवने सम्पूर्ण तस्य परिवर्तनम् अभवत् एव, इदानीं भवन्तः अग्रे धूम्रपानं न कुर्वन्ति, अतः तद् अधिगमः अभवत्, इत्युक्ते बालानाम् अवबोधनम् अभवत् एव, बालबोधनमेव अधिगमः इति वक्तुं शक्नुमः एव। परिस्थित्यां स्थायी परिवर्तनमेव अधिगमः इति उच्यते एव, तस्य अन्य एकः परिभाषा अस्ति। परवर्ती प्रश्नः अस्ति बालेभ्यः रोचते कक्षा प्रणाली, कथा प्रणाली, प्रवचन प्रणाली, उपदेश प्रणाली। सर्वदा अस्माकं ध्यानं दातव्यं कक्षा शिक्षणक्षेत्रे अथवा कक्षायां लघुबालानां कृते सर्वदा किं रोचते, नाम कथा प्रणाली। ये बालाः सन्ति तेषां कृते सर्वदा रोचते एव कथा प्रणाली, नाम पंचतंत्रता कथा भवतु, प्राथमिकछात्राणां कृते सर्वदा रोचते एव कथा प्रणाली एव। सम्यक् विकल्पः अत्र विकल्पः द्वितीयः एव भवति एव। परवर्ती प्रश्नः अस्ति बालबोधार्थं विशेषणं पाठनीयं, लघुबालानां कृते अधिकाधिकं किं पाठनीयं, पंचरात्रं, पंचतंत्रं, चर्पटकपञ्चरिका, गीतगोविन्दं। पंचरात्रं तु एतद् भवति भासस्य एकं नाटकं भवति, अवगच्छन्तु एव, पंचरात्रं भासस्य एकं नाटकम् अस्ति, तत्र सामान्यरूपेण अत्र वदामि एव। एकवारं किं भवति, महाभारतयुद्धात् पूर्वं दुर्योधनः किं करोति, एकस्य यज्ञस्य आयोजनं करोति, यज्ञे आहुति प्रदातुं सः आह्वयति एव स्वस्य गुरुं द्रोणाचार्यं, दक्षिणरूपेण तत्र तस्य गुरुः वदति, नाम स्वस्य राज्यात् अर्धभागं सः इच्छति तदा दुर्योधनः तत्र प्रपञ्चं कृत्वा वदति यदि पञ्चरात्र अभ्यन्तरे यदि पाण्डवानां सह यदि अन्वेषणं कृत्वा दर्शयति तर्हि सः अर्धभागं दास्यति। एवं प्रकारेण द्रोणाचार्यः अपि किं करोति, पञ्चरात्रि अभ्यन्तरे एव पञ्चपाण्डवानाम् अन्वेषणं कर्तुं समर्थः भवति। अनन्तरं सः दुर्योधनः अपि सङ्कल्पानुगुणं स्वस्य राज्यात् अर्धभागमपि प्रदानं करोति एव। अनन्तरमस्ति पंचतंत्रस्य रचनाकारः भवति विष्णुशर्मः एव। लघुबालानां कृते एव अत्यन्त उपयोगी कथा भवति एव, पशुपक्षिणां चरित्रम् आधारीकृत्य एव कथा भवन्ति, अत्यन्त उपयुक्तः। इदानीं कार्टून् चैनल् अस्ति तथैव अस्ति। चर्पटपञ्चरिका एतत्तु इदानीमेव एतस्य नाम शृणोमि। गीतगोविन्दस्य रचनाकारः भवति जयदेवः, भक्तकविनाम्ना अपि प्रसिद्धः भवति। अयं जनः जयदेवः उत्कलप्रदेशस्य भवति एव, अतः गीतगोविन्दमपि न पाठनीयम्। अतः सम्यक् विकल्पः अत्र भवति द्वितीय विकल्प एव पंचतंत्रम् इति, पंचतंत्रमेव बालानां कृते अधिकाधिकं पाठनीयमेव। परवर्ती प्रश्नः अस्ति एनसीटी इत्यस्य विस्तृतं रूपं किम् अस्ति, राष्ट्रीय माध्यमिक शिक्षा परिषद, राष्ट्रीय शैक्षिक अनुसंधान परिषद, राष्ट्रीय शिक्षक शिक्षा परिषद, राष्ट्रीय प्रशिक्षण परिषद। एनसीटी इत्युक्ते आङ्ग्लभाषा अवगच्छन्तु नेशनल काउन्सिल ऑफ टीचर्स एजुकेशन। अतः सम्यक् विकल्पः अत्र भवति राष्ट्रीय शिक्षक शिक्षा परिषद, इत्युक्ते
राष्ट्रीय इत्युक्ते नेशनल, टी इत्युक्ते टीचर्स शिक्षा परिषद एजुकेशन डिपार्टमेंट एव, एनसीटीई इत्युक्ते नेशनल काउंसिल ऑफ टीचर्स एजुकेशन एव भवति। राष्ट्रीय माध्यमिक शिक्षा परिषद नाम किम्? एवं प्रकारेण अत्र समुचित विकल्प भवति राष्ट्रीय शिक्षक शिक्षा परिषद इति एव। परवर्ती समये गच्छामः परवर्ती विकल्पं प्रति। राष्ट्रीय शिक्षा दिवस कस्य महापुरुषस्य जन्मदिनाङ्कः? राष्ट्रीय शिक्षा दिवस, बहुजना एतत् शिक्षक दिवस इति चिन्तयन्ति, किन्तु एतत् किं भवति? शिक्षा दिवस इति भवति। शिक्षक दिवसं परिपालनं भवति सेप्टेम्बर् 5, एतस्य पालनं भवति सेप्टेम्बर् 5। तत्र सर्वपल्ली राधाकृष्णन् महोदयस्य जन्मानुगुणमेव शिक्षकदिवसस्य पालनं भवति, किन्तु प्रश्नः अत्र अस्ति शिक्षादिवसस्य पालनं कस्य महापुरुषस्य जन्मदिनाङ्कः? अत्र चत्वारः विकल्पाः सन्ति। मौलाना अब्दुल कलाम आजाद महोदयस्य, अथवा सर्वपल्ली राधाकृष्णन् महोदयस्य, यतोहि शिक्षकदिवसस्य पालनं भवति अतः अयं विकल्पः न भवति। जाकिर हुसैन महाभागस्य, पुनश्च दयानन्द सरस्वती महाभाग, सर्वे एव शिक्षाशास्त्रिणः। अत्र समुचित विकल्प भवति एव। प्रथम विकल्पः एव भवति मौलाना अब्दुल कलाम आजाद महोदयस्य एव जन्मजयन्ती अनुगुणं तत्र एव राष्ट्रीय शिक्षा दिवसस्य पालनं भवति नवेम्बर् मासस्य 11 दिनाङ्के। नवेम्बर् मासस्य 11 दिनाङ्के एव राष्ट्रीय शिक्षा दिवसस्य पालनं भवति। राष्ट्रीय शिक्षक दिवसस्य पालनं भवति सेप्टेम्बर् 5 एव, टीचर्स डे रूपेण पालनं भवति। तत्र सर्वपल्ली राधाकृष्णन् महोदयस्य जन्मजयन्ती अनुगुणं पालनं भवति, किन्तु मौलाना अबुल कलाम महोदयस्य जन्मजयन्ती अनुगुणं शिक्षा दिवसस्य पालनं भवति। परवर्ती प्रश्न अस्ति ऑपरेशन ब्लैकबोर्ड इत्यर्थं कार्यक्रमः आसीत्। ऑपरेशन ब्लैकबोर्ड इति कार्यक्रमं किमर्थम् आसीत्? प्रायः जनाः जानन्ति एव, विद्यालये ब्लैकबोर्ड न आसीत्, अतः सर्वकारिकं योजनां चालितवान् ऑपरेशन ब्लैकबोर्ड। एकवर्षाभ्यन्तरे एव प्रायः 3,988 एवं कापि संख्या आसीत्। एतासु विद्यालयेषु एव शिक्षकाणां नियुक्ति पाठदान शिक्षादानस्य आरम्भः भवति। भिन्नरूपेण अस्ति, एतस्मिन् विषये अनन्तरं चर्चयामः एव। ऑपरेशन ब्लैकबोर्ड इत्यर्थं कीदृशः कार्यक्रमः आसीत् एव? प्राथमिकविद्यालयानां कृते, विश्वविद्यालयानां कृते, माध्यमिकविद्यालयानां कृते, नवोदयविद्यालयानां कृते। पश्यामः चेत् तत्र समुचित विकल्पः भवति एव। ऑपरेशन ब्लैकबोर्ड इति नियमः नाम ऑपरेशन आसीत् अथवा कार्यक्रमः आसीत् प्राथमिकविद्यालयानां कृते। 1988-89 तम वर्षे एव एतस्य प्रारम्भः अभवत्। 88-89 वर्षे एव एतस्य प्रारम्भः अभवत् एव ऑपरेशन ब्लैकबोर्ड। यस्य लक्ष्यम् आसीत् न्यूनातिन्यूनं प्राथमिकविद्यालयेषु एव शिक्षादानं निश्चितरूपेण सम्यक् रूपेण प्रचलति, तत्र व्यवस्था सम्यक् भवेत्, एतदर्थमेव ऑपरेशन ब्लैकबोर्ड इति कार्यक्रमस्य आरम्भः अभवत् एव। मित्राणि, एतेव अद्यतन 30 प्रश्नाः आसन्, येषां विषये सम्पर्के वयं सम्प्रति चर्चां कृतवन्तः। पुनः मिलामः नूतनप्रश्नैः साकम्। इतोपि तत्र शिक्षण अभिरुचिसम्पर्के आलोचनां कुर्मः। व्याकरणसम्पर्कीय सन्धिसम्पर्कीय कक्षा अग्रे भविष्यति। मिलामः पुनः। तावत्पर्यन्तं विरमामि। जयतु भारतं, वदतु संस्कृतं। वन्दे मातरम्। धन्यवादः मित्राणि।